रुद्रध्यानम् ॐ अस्य श्रीरुद्राध्याय प्रश्नमहामन्त्रस्य अघोरऋषिः अनुष्टुप्छन्दः शङ्कर्षणमूर्तिस्वरूपो योऽसावादित्यः परमपुरुषस्य एष रुद्रो देवता नमः शिवायेति बीजम् शिवतरायेति शक्तिः महादेवायेति कीलकम् श्रीसाम्ब सदाशिवप्रसादसिद्ध्यर्थे जपे विनियोगः अग्निहोत्रात्मने अङ्गुष्टाभ्याम् नमः दर्शपूर्णमासात्मने तर्जनेभ्याम् नमः चातुर्मास्यात्मने मध्यमाभ्याम् नमः निरूढपशुबन्धात्मने अनामिकाभ्याम् नमः ज्योतिष्टोमात्मने कनिष्ठिकाभ्याम् नमः सर्वक्रत्वात्मने करतलकरपृष्ठाभ्याम् नमः अग्निहोत्रात्मने हृदयाय नमः दर्शपूर्णमासात्मने शिरसे स्वाहा चातुर्मास्यात्मने शिखायै वषटे निरूढपशुबन्धात्मने कवचायुः ज्योतिष्टोमात्मने नेत्रत्रयाय वौषटे सर्वक्रत्वात्मने अस्त्राय भटे भूर्भुवस्वरमिति दिग्बन्धः ध्यान आपादालनभस्तलान्दभुवनब्रह्माण्डमाविस्फुरज्योतिष्पाटिकलिङ्गमौलिविलसत्पूर्णेन्दुवान्दामृतैः अस्तोकाप्लुतमेकमीशमनिशम् रुद्रानुवाकाञ्चपन्ध्यायेद्दीक्षितसिद्धये ध्रुवपदम् विप्रोऽभिषञ्जे शिवम् सञ्च मे मयश्च मे प्रियञ्च मे नु कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविश्च मे ज्ञात्रञ्च मे सोश्च मे प्रसोश्च मे श्रीरञ्च मे लयश्च मृतञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे नमिन्द्रञ्च मे भयञ्च मे सुखञ्च मे सगणञ्च मे शोषा च मे सुदिनञ्च मे ॐ शान्तिः शान्तिः शान्तिः